देवी साधु महाभाग्ये महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं शरणां मुक्तिमुक्तिदं राजवस्यकरं दिव्यं पुण्यात्मिनिर्गणफलं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्वनं परमादीनां परान्तानां विधीनां विजयायकं समस्तदेव संसेव्यं मणिमादर्शसिद्धं श्रीमद्रवो नोकेन देवी प्रत्यक्षदायकं तव प्रीत्याच वक्ष्यामि समाहितमनासुरो अष्टोत्तरशतस्याच महालक्ष्मीस्तुदेवः ीं बीजपद्मिकृतं चतुष्कोणेश्वरी अनन्यासकरन्यासविशालमैत्रीविदा ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणे नानाविधैर्भूषितां भक्ताभीष्टवरप्रदां हरिहरब्रह्मादिसेवितां पार्श्वे पङ्कजशङ्खपद्मनिर्विलां सदाशिविभिः सर्वजनने सर्वोदरस्ते सर्वत्रां सुखकथमादिशोभे भगवती हरिहरे मनोज्ञे त्रिभुवनभूमितरिपुत्रं सर्वभूतहितपरां श्रद्धां विभूतिं नमामि परमात्मिकां वाचां पद्मालयां पद्मां शुचिं स्वाहां सदां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्पां विभावरीं अतिनित्यनिधिं कीर्तां वसुधां वसुधारिणीं नमामि कमलाकान्तां कामाक्षीं क्रोधसम्भवां अनुग्रहप्रदां बुद्धिं अनघां परिवल्लभां अशोकामृतां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगर्भिणीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं परमां नमामि चन्द्रभद्रां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्द्रां इन्दुशीलाम् आधारजननीं पुष्टिं शिवां सुकरीं सुनीं विमलां विश्वजननीं पुष्टिं दारिद्र्यनाशिनीं ीपुष्करणीं शान्तां शुक्लमाल्याम्बरां श्रियां भास्करीं निर्मलयां वरारोहां विश्वस्वरीं वसुन्धरां उदारां हरिणीं मयामारिणीं धनराजकरीं सिद्धिं शरणसौम्यां सुभद्रां नुपरेश्वरदानन्दां वरलक्ष्मीं वसुप्रभां शुभां निर्मलकारां समुद्रतनयां जयां नमामि मंगलां देवीं विष्णुभक्तसहस्रां विष्णुपत्नी प्रसन्नाक्षीं नारायणसमाश्रितां दारुजगं श्रीदेवीं सर्वोपद्रवाणीं नवदुर्गा महाकाली ब्रह्म विष्णु शिवाख्यां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं देवसमुद्रराजनयां श्रीरङ्गराजेश्वरीं दासीभूतसंस्कृतयोगतावलोकैकदीपाकुरां श्रीमन्मङ्गलराजगुरुगोत्रैकराजां वामदेवकुटुम्बिनीं वन्दे मुकुन्दप्रियां नमामि कमले कमलायताक्षी श्रीविष्णुभगवान् विश्वमातः श्रीलोकदे कमलकोमलगर्भगौरी लक्ष्मी प्रसीदतं नमामि शरण्ये त्रिकालज्योतिर्दिग्गां षण्मासं श्रीदेव्याः दारिद्र्यं संकुटुम्बा सर्वमाप्नोत्यर्थतः देवी नाम सहस्रेषु पुण्यमस्तोत्रं कृतं येन श्रीमवाप्नोति कोटिजन्मदरिद्रः भ्रूभारे सदन्धीमां पठे स्वस्तरमार्जनम् अष्टैश्वर्यमवाप्नोति कुबेरे बहुदरे दारिद्र्यमोचनं नाम स्तोत्रमभावरचितं येन श्रीमवाप्नोति कोटिजन्मदरिद्रः बुद्धात्रिपुरां भोगान् अस्य सारिणीमयात् प्रातःकाले पठे नित्यं सर्वदुःखोपशान्तये पठन् सुचिन्तये देवीं सर्व